ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं नारायणः परो व्यक्तात् अंडमव्यक्तसंभवं अंडस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी ओं नमो भगवते वासुदेवाय। श्रुतिस्मृतिपुराणानां आलयं करुणालयं नमामि भगवत्पादशंकरं लोकशंकरं। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासंप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो गुरुभ्यो नमो नमः। भगवद्भक्तेषु सद्गुरु भक्तेषु च इदानीं मया गीतासु अधिकृत्य कांश्चन श्लोकान् संस्कृतभाषया व्याख्यास्यामि। विशेषतः ये हिमालये तपोभूमौ तत्र शंकरभाष्य आचार्याः अध्यापिनः ते तत्र समागताः तेषां सन्निधौ इदं यत् मया वक्तव्यं तद् मम महत् सौभाग्यं विशेषतः संस्कृतमाध्यमेन। अन्या गतिः नास्ति। अहं मलयाळभाषां न जानामि, आङ्ग्लभाषामपि न जानामि, केवलं संस्कृतमात्रं जानामि। अतः यावच्छक्ति संस्कृतेनैव सावधानं किञ्चित् किञ्चित् कथयिष्यामि। मम परिचयः महान् कृतः, वस्तुतः परिचयः तावान् नापेक्षितः। केवलं गुरुभक्तः, शङ्करभक्तः, भगवद्भक्तः एवता पदत्रयेण पर्याप्तम्। अन्यत् सर्वं पूर्वजानां गुरूणाम् अनुग्रहात् प्राप्तम्। अद्य गीतासु स्थितप्रज्ञलक्षणम् इति पञ्चश्लोकाः व्याख्येयाः। मम जीवने परमम् इष्टतमं शाङ्करं भाष्यं, विशेषतः अत्र शाङ्करभाष्याञ्जलिः इति कार्यक्रमः पूर्वं द्वारकानगर्याम् अहं दृष्टवान्। अत्रापि तदेव प्रचलिष्यति इति महत्या आशया अत्र आगतः। किन्तु मम शरीरदौर्बल्यवशात् अन्यान्य कारणात् पूर्णम् अत्र भागी भवितुं न शक्ष्यामि। अस्तु नाम इदानीं विषयं प्रविशामि। शाङ्करं भाष्यं किञ्चित् किञ्चित् पठामि, पूर्णतया पठितुं न इदं नायं कालः। विशेषतः अत्र एकं वाक्यम् अस्माभिः लक्षणीयं। सर्वत्र हि अध्यात्मशास्त्रे कृतार्थलक्षणानि यानि तान्येव साधनानि उपदिश्यन्ते यत्नसाध्यत्वात्। अत्र स्थितप्रज्ञलक्षणं किं प्रयोजनम् इति। स्थितप्रज्ञशब्दस्तु स्थिता प्रज्ञा अहमस्मि परं ब्रह्म इति यस्य बुद्धिः वर्तते सः स्थितप्रज्ञः, नाम ब्रह्मनिष्ठः, ब्रह्मज्ञानी इत्यर्थः। स्थितप्रज्ञस्य लक्षण कथनेन किं प्रयोजनं किम् इत्युक्ते, मम मतेन त्रीणि प्रयोजनानि सन्ति। प्रथमं प्रयोजनं साधकानां साधनमिति भाष्यकारेणैव उक्तं। स्थितप्रज्ञस्य यद् लक्षणं सर्वेषाम् अस्माकं ये साधकाः जिज्ञासवः मुमुक्षवः सन्ति तेषां साधनं। द्वितीयं प्रयोजनं साधकानां सद्गुरुः अपेक्षितः। सद्गुरोः अन्वेषणम्, आचार्यस्य अन्वेषणम् आवश्यकं। तत्र विशेषतः यः स्थितप्रज्ञः स एव आचार्यो भविष्यति इति आचार्यान्वेषणमपि आवश्यकम्। तृतीयं प्रयोजनं श्रवणमननिधिध्यासनानि अस्माभिः प्रत्यहं क्रियमाणम् अस्ति, क्रियमाणानि सन्ति। वस्तुतः कदा तस्य निष्ठा भविष्यति इत्युक्ते, यदा प्रज्ञा स्थिता भवति तदानीं स्वानुभवगम्यः अयमर्थः
अतः स्थितप्रज्ञलक्षणेन अनुभवगम्योऽर्थः परमार्थः यदा स्वानुभवेन निश्चितो भवति तदानीं स्थितप्रज्ञलक्षणं स्वयं प्राप्तं तदर्थम् आचार्यः अपेक्षितः आचार्यापेक्षया विशेषतः शिष्यस्य योग्यता आवश्यकी योग्यता अत्र प्रपञ्चे नित्यानित्यवस्तुविवेकः इहामुत्रार्थ फलभोगविरागः शमदमादि साधनसम्पत् मुमुक्षुत्वञ्च इति साधनचतुष्टयं यत् शारीरिकमीमांसाभाष्ये भाष्यकारेण लिखितं तत्र अत्रापि यदुक्तं तदेव शमदमादिसम्पत्स्वेव स्थितप्रज्ञलक्षणान्यपि निवेशयितव्यानि एतावता ग्रन्थसन्दर्भेण साङ्ख्ययोगः कर्मयोगश्च समाप्तः वस्तुतः प्रधानो योगः साङ्ख्ययोगः ज्ञानयोग एव अयमेव योगो विवक्षितो भगवता इति भाष्यकारः चतुर्थे अध्याये पीठिकासु कथयति अतः ज्ञानयोग एव प्रधानं तथापि सोपानपरम्परया कर्मयोगे स्थितानामेव ज्ञानयोगः प्राप्तुं शक्यते इति कृत्वा कर्मयोगः प्रवृत्तिलक्षणो धर्मः ज्ञानयोगः निवृत्तिलक्षणो धर्मः इति वेदोक्तधर्मविभागं कृत्वा एतावता कालेन विस्तरेण प्रतिपादितः अहमिदानीम् इमम् अंशं कथयितुमिष्यामि कर्मयोगेन ज्ञानयोगं प्राप्तुं कथं सोपानानि भवन्ति इति कर्मयोगे योगशब्दः अस्ति किल तत्र योगो नाम कः इत्युक्ते गीतासु उक्तं समत्वं योग उच्यते इति तथापि मम हृदये अस्ति योगो नाम भगवद्भक्त्या भगवता सह सम्बन्ध एव योगः कर्म भगवद्भक्त्या सहितश्चेत् कर्मयोगो भविष्यति ध्यानं भक्त्या सहितं ध्यानं ध्यानयोगः ज्ञानमपि भगवद्भक्त्या सहितं ज्ञानयोगो भविष्यति अतः भक्तिरेव भगवत्सम्बन्धं कल्पयति इति योगशब्देन भगवद्भक्तिः परम्परया कर्मयोगेन ध्यानयोगेन भक्तियोगेन ज्ञानयोगेन च अस्मान् सर्वत्र प्रापयति इदानीं कथं भक्तियोगः अस्मान् तत्र प्रापयति इति वक्तुम् अद्यतन मम विषयः भक्तिरस एव वस्तुतः अत्र उक्तं भक्तिरसस्य विघ्नाश्चे साधनानि कानि इति वक्तव्यं कर्मयोगे तावत् मनुष्यस्य स्वकर्तव्यं यदस्ति स्वे स्वे कर्मण्यभिरतः स्वकर्मणा तमभ्यर्च्य इति स्वकर्तव्यं भगवता यदुक्तं तत्सर्वं भक्त्या ईश्वरार्पणबुद्ध्या क्रियते कर्मयोगो भविष्यति पुनः प्रश्नः भवति कर्तव्यं नाम किं किं कर्तव्यं मनुष्येण इत्युक्ते मम मनसः निश्चयः मनुष्यधर्मः इति मनुष्यकर्तव्यः कुटुम्बधर्मः इति कौटुम्बिकं कर्तव्यं ततः परं सामाजिको धर्मः इति सामाजिकं कर्तव्यं ततः परम् इदानीं लुप्तप्रायं वर्णाश्रमधर्मः इति सोपि धर्मः ततः परं राष्ट्रधर्मः इत्यापि इत्यपि अस्ति एते धर्माः कर्तव्यानि यानि उक्तानि मनुष्यधर्मे अन्नसम्पादनं गृहशुद्धिः इत्यादिकम् अवश्यं कर्तव्यमेव मनुष्यस्य आलस्यं परमशत्रुः आलस्यं विहाय यः कर्माणि करोति तस्य कर्तव्ये प्रवृत्तिर्भविष्यति प्रत्यहम् अन्नार्थं तु कर्तव्यं शरीरयात्रापि च ते न प्रसिद्धेदकर्मणः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः अतः अन्नसम्पादनं कर्तव्यम् अन्नार्थं किमपि कर्तव्यम् इदानीन्तनकाले अन्नार्थं जलार्थं प्रकाशार्थं सर्वत्र धनम् आवश्यकं धनं विना एकं दिनमपि न चलति पूर्वं तथा नासीत् अस्माकं ग्रामे यः कोपि इदानीमपि अस्ति यः कोपि आगच्छतो
अन्नम स्व अन्नम दत्वा धन्यम मन्यन्ते जनाः आतिथ्यम वयम अद्य कृतवन्तः अतिथिः लब्धः इति। किन्तु इदानीं किं भवति, प्रत्येकस्य शाकस्य अन्नम् शाकस्य धनम् आवश्यकं, पुष्पाणां धनं, फलं धनं, क्षीरस्यापि धनं, सर्वत्र दीपस्य धनं देयं। सन्यासीजनानाम् अस्माकं ऋषिकेशे वस्तुं प्रतिमासं लक्षाधिकं व्ययः भविष्यति। किं वक्तव्यं, कलियुगस्य माहात्म्यं बहु कष्टम्। एवं धनेन विना अन्नमेव न सिध्यति, इदं सर्वेषाम् अनुभवगम्यमेव। तर्हि अन्नमात्रेण पर्याप्तं वा इत्युक्ते न, अन्नं तु जीवितार्थे आवश्यकं, किन्तु अन्नार्थमेव जीवितमिति न कोऽपि चिन्तयति। अतः अन्नार्थं कियत्कालं कर्तव्यमिति अस्माभिरेव चिन्तनीयं, ततः परम् अवशिष्टः कालः कथं योजयितव्यः, कथं प्रयोक्तव्यः इति। अन्नं सम्पादयन्ति एकस्मिन् कुटुम्बे, एकः सम्पादयित्वा पत्नी पतिश्च दम्पती उभे अपि सम्पादयतः। इदानीं गृहं बद्ध्वा एक अन्यत्र कार्यार्थं गच्छति, अन्यः अन्यत्र गमिष्यति, गृहे कोऽपि नास्ति, कथं कुटुम्बः इति। कुटुम्बो नाम गृहे कोऽपि स्यात्, पुत्राणां पालनं, पुत्राणां वर्धनं, मातापितॄणां शुश्रूषा सर्वं गतम्। इदानीं किं कः कालः अयं, यदि कौटुम्बिकी व्यवस्था नष्टा भविष्यति चिन्तयन्तु, ततः परं मनुष्याणां समाजः इति न भवति, समाजः प्राणिनां समूहः। पाणिना व्याकरणे उक्तं समाजशब्दः व्यवस्थानुगुणं ये जीवन्ति मनुष्याः तेषामेव समाजः इति। अन्यथा यथा कथञ्चित् एकत्र वसन्ति चेत् कम्युनिसं देशे वसन्ति, तदा समाजः न, प्राणिनां समूहः। भवन्ति पुत्राः, भवन्ति जनाः शिशवः, तेन किमपि न सिध्यति। अतः अस्माकं कर्म इत्युक्ते वस्तुतः लौकिकं कर्म आरभ्य, ततः यदि शक्यते वैदिकं कर्म तदपि कर्तव्यम्। अत्रैव गीतासु उक्तं यज्ञात् भवति पर्जन्यः इत्यादिकम्, अतः एवं प्रवर्तितं चक्रम् इत्यादि उक्तम्। अतः सृष्टिरक्षणाय यज्ञादिकम् अनुष्ठेयं। वस्तुतः कर्ममात्रकृतेन किमपि न भवति, कर्मणा सह किं भवेत्, भगवत्प्रेम भवेत्। तेन किं भविष्यति इति अहं वदिष्यामि। इदानीं प्रेम भगवति दृढा वर्तते, भगवद्वचनं वेदवचनं स्मृतिवचनम् अस्माकं पूर्वजानां वचनं, तदनुगुणं यदि कर्म कुर्मः चेत् प्रेम तत्र भवति। कर्म कुर्मः, कर्मणां फलं नैव अपेक्षामहे, यतोहि यत्र प्रेम भवति प्रेम्णः अभिव्यक्तिरेव कर्म भवति। गृहे जनाः आगच्छन्ति अस्मदीयाः, बहु प्रेम्णा अस्माकं ग्रामे भवति काफ़ी, आगतस्य प्रथमं काफ़ी दानं करिष्यामि इति। किन्तु स काफ़ीं दत्त्वा आत्मानं कृतार्थं मन्यते, अहम् एकं चषकं काफ़ीं दत्तवान् इति। ओ मौल्यं चेदिति न पृच्छति, तत्र धनचिन्ता नास्ति, प्रयोजनचिन्ता नास्ति। यत्र प्रेम्णः अभिव्यक्तिः कर्म भवति, तस्य कर्मणः पुनः फलान्तरं नापेक्षते। इदं सूत्रं जगति, माता पुत्रस्य कियन्ति कर्माणि करोति, बाल्ये उदरे एव परमप्रेम्णा पुत्रं हार्य तस्य सर्वं शौचादिकं कृत्वा मृदु वार्तया भाषां शिक्षयित्वा तथा अन्नं ददाति, भाषां शिक्षयति, तथैव गुणाः ये गुणाः अपेक्षिताः तानपि कथारूपेण कथयति, अन्याश्च चारित्र्यमपि सम्पादयति, सम्यक् रक्षति। सा पृच्छति वा मम कर्मणः किं प्रयोजनमिति, कदापि न पृच्छति। कुतः, तादृशं प्रेम। अतः यत्र प्रेम भवति तत्र त्यागः वर्तते, यत्र कामः भवति तत्र
अपेक्षा भवति इदं मे स्यात् इदं मे स्यात् इति अतः अहं वदिष्यामि अस्माकं सर्वेषु कर्मसु इदम् एकम् आवश्यकं भगवत् प्रेम परमं प्रेम अस्माकं जीवने तात्कालिकं प्रेम टेम्पररी प्रेम एकं परमं लक्ष्यं प्रेम एकं लक्ष्यं प्रेम भगवत् प्रेम सर्वदा अस्मासु हृदये सन्निहितः सर्वदा अस्मान् रक्षति सर्वसाक्षी सर्वान्तर्यामी तादृशः परमेश्वरः अस्माकं यः कश्चिदस्तु अपि वा पापी स्यात् अपि वा कुत्सितः जनः स्यात् दुष्टो वा स्यात् स हृदयान् नापसर्पति कदापि नापगच्छति तादृशः परमात्मा हृदये वर्तते तस्मिन् प्रेम दृढा भवति तदर्थम् इतराणि तात्कालिकप्रेम परिसरं कौटुम्बिकं प्रेम वत्सप्रेम परमं लक्ष्यं तत्रैव भवेत् अन्यथा किं भविष्यति मम मनसि एवमस्ति अहमिदानीं यत् कथयामि अहं बाल्ये न किञ्चित् कृतवान् एषः एवमेवमिति वदन्ति किल मम प्रयत्न एव नास्ति सर्वथा मातापितरौ आचार्यः त्रयाणां प्रसादात् अहम् इत्थम् अत्र आगतः यथा मातृमान् पितृमान् आचार्यवान् वेद वेदेषु एतदेव उक्तं माता बाल्ये प्रेम्णा यद् भोजयति तदानीं सा आचार्या केवलं माता पोषयति इति न प्रथमा आचार्या का माता एव तस्या एव त्यागः मम मनसि कदाचिदेवं चिन्ता आसीत् कुतः स्त्रीणां सन्न्यासः नास्ति शास्त्रे इति नापेक्षितं जीवनमेव त्यागरूपं किमर्थः सन्न्यासः स्वभावसिद्धः सन्न्यासः अतः ते माता शिशून् यदा पालयति तदानीं कथाः कथयति एवमस्ति रामस्य कथा इति कथां शृण्वन् यदा भक्षयति इदानीं जनाः टी वीं पश्यन्तः भक्षयति दौर्भाग्यम् अस्माकं तदानीन्तने रामायणकथा भारतकथा कथामेकां वदति चेत् बालः कथं भक्षयति सर्वम् आहारं तस्य त्रिधा गुणः रामस्य चारित्र्यं परमेश्वरे भक्तिः तथा देहस्य पुष्टिः यथा भागवते उक्तम् अनुक्षण तुष्टिः पुष्टिः क्षुधपायोनुघासम् आरम्भः न श्रुतः बहु समीचीनः श्लोकः प्रबोधः विरागश्च त्रयमेतत् त्रिक एककालः प्रपद्यमानस्य यथाश्नतः स्युः तुष्टिः पुष्टिः क्षुधपायोनुघासम् इति भागवतकारः वदति भगवत्कथा शृण्वन् अन्तःकरणे तुष्टिः शरीरे पुष्टिः सर्वरोगनिवृत्तिः एवं माता बाल्ये एव भक्तिबीजं स्थापयति सा एव भक्तिः ममापि लब्धा मम मातृमुखात् अतः मम माता प्रशस्ता माता अस्य इति मातृमान् माता अस्य अस्ति इति मातृमान् न भूमनिन्दा प्रशंसासु यः व्याकरणमधीते स सम्यक् जानाति प्रशस्ता माता अस्य शिशोः अस्ति इति अहं मातृमान् तथा पिता उपनीय मां गुरुकुले निधाय किमुक्तवान् पिता अस्य शुश्रूषां कुरो विद्या लभेत वा न वा इति तादृशः आचार्यः मया लब्धः प्रायेण अस्मिन् प्रपञ्चे न कस्यापि तादृशः गुरुः लभ्यते कीदृशः साक्षात् शङ्कर एव निरन्तरं शङ्करभाष्यम् अधीते अध्यापयति आसुप्ते रामृतेः कालमिति तादृश आचार्यसन्निधौ तस्या सेवा कृता मया किं किम् अधीतं शाङ्करं भाष्यं किम् अधीतं तन्नावश्यकं यदा जीवने बाल्ये बाल्ये नाम टीन् एज् इति वदन्ति किल तस्मिन् काले इतोपि दुष्टः संस्कारः नैव आगतः तस्मिन् समये यदि कश्चित् महात्मा लभ्यते तादृशं गुरुमन्विष्य तस्य सेवां सम्यक् यः करिष्यति तस्य जीवनं परमोत्कृष्टं तस्य सम एव न कोऽपि अस्ति तादृशः धीरो भविष्यति यथा विवेकानन्दः विवेकानन्दस्य परमहंसप्रेम्णा तादृशवर्धनं विवेकानन्दः पूर्वं नाङ्गीकृतवान् रामकृष्ण परमहंसान् किन्तु परमहंसानां प्रेम तादृशमासीत् तथा येन गुरुप्रेम लब्धं
तस्य शिष्यस्य कियत् भाग्यम्। अतएव वदाम्यहम् कर्मयोगे कृते भगवान् किं करिष्यति सत्संगं प्रापयति। कदाचित् तत्र अत्रस्मिन् अद्वैताश्रमे एतावन्तः सत्संगजनाः आगताः, इदेषाम् अत्रस्थानां भाग्यमिदं। यदा एवं सत्संगः लभ्यते तस्मिन् सत्संगे तस्य एकः आचार्यः लभ्यते, मनसः अनुगुणः आचार्यः कश्चन भविष्यति, तस्य पादं गृह्णाति, भवानेव मम जीवने आचार्यः इति। अवश्यं सः कृतार्थो भविष्यति। यस्य देवे परा भक्तिः यथा देवे तथा गुरौ, तस्य इते कथिता ह्यर्था प्रकाशन्ते महात्मनः। अतः जीवने कर्मयोगम् अनुष्ठाय मातृमुखात् भक्तिं गुणं राष्ट्रप्रेम च, विशेषतः अस्मिन् सन्दर्भे कुतः वदामि, अस्माकं राष्ट्रम् इदं विशेषतः अत्रैव व्यवस्था अस्ति, अत्रैव अध्यात्मशास्त्रं जीवति, राष्ट्रं न जीवति वयं न जीवामः। अतः राष्ट्रभक्तिः भगवद्भक्तिः मातृमुखात् श्रोतव्या, भाषा च मातृभाषा, अन्या भाषा शिक्षिता भाषा भविष्यति, मातृमुखात् या श्रुता भाषा सा एका एव भाषा मातृभाषा। अतः मातृमुखात् संस्कारं लब्ध्वा पित्रा संस्कारम् उपनयनादिकं लब्ध्वा ततः परं गुरुकुलं प्रविशति किल, किमधीते इति इदानीं प्रश्नः। मनुष्येण किं किम् अध्येतव्यं? मम भाषा अध्येतव्या अवश्यं व्यवहाराय, वृत्तिः जीवनोपायः जाब् इति वदन्ति, सापि एका लब्धव्या, अन्यथा जीवने किं स्यात्, न कापि मां प्रणेष्यति। इदानीं ग्रामजनानाम् अस्माकं तरुणानाम् एका भीति, तत्र इति न, अत्रापि भवति, बालिकाजनाः ग्रामस्थान् न परिणयन्ते, नेच्छन्ति। यदि सः ऐ टि बेङ्गलोर्नगरे वसति तस्य विवाहः, अन्यथा विवाहो न भविष्यति। कीदृशी दुरवस्था अस्माकं राष्ट्रस्य, किं केवलं तत्र विद्यमानश्चेत् त एव धीरो वा, आङ्ग्लभाषया व्यवहरति इत्येव स उत्तमो वा, स एव बुद्धिमान् वा? नैव। यः कोऽपि आङ्ग्लभाषया व्यवहरति चेत् स उत्तमोत्तमः इति यदि मन्येत, गौरवं दद्यात्, तत् समाजस्य दौर्भाग्यं तत्। अतः अहं वदिष्यामि, जीवने एकं व्रतं दृढनिश्चयः स्यात्, अवश्यं मया एताः विद्याः अवश्यं शिक्षणीयाः, काः काः इति। भाषा अध्येया इति एकं, तत्र प्रथमं भाषा वस्तुतः परिसरेण मातृमुखेण या भाषा, अत्र मलयाळम् अस्ति, अस्माकं प्रदेशे कन्नडमस्ति, संस्कृतमपि व्यवहारे अस्ति, या कापि व्यावहारिकी भाषा एका आवश्यकी, तत्र नास्ति सन्देहः। किन्तु ततः परं किं किम् अध्येयमिति चिन्तनीयं, फिसिक्स्, केमिस्ट्रि, बयालजि, किं तदधीत्य किं प्रयोजनम्? अनन्तरं पदवीं प्रयच्छन्ति, अनन्तरम् एषः लिखति अहम् उद्योगं करिष्यामि, भवतां दासो भूत्वा अहम् इदं करिष्यामि इति, स तत्र दासः, कुत्र? संस्थासु, तस्य स्वातन्त्र्यमेव नष्टं, किं प्रयोजनं तेन? अहं वदामि इदानीं किं किम् अध्येयमिति। वस्तुतः गीतासु सर्वमुक्तं, प्रथमं नीतिशास्त्रम् अध्येयं, धर्मशास्त्रम् अध्येयं, भक्तिशास्त्रम् अध्येयं, तत्त्वशास्त्रम् अध्येयम्, अनन्तरं तावद् धर्मशास्त्रे नीतिशास्त्रे च वैविध्यता अस्ति। अत्र शाङ्करे भाष्ये अधीते सर्वाण्यपि एतानि अधीतान्येव, नावश्यकी इतरेषाम् अध्ययनम्। अतः संस्कृतशाङ्करभाष्यं मया अध्येतव्यमेव इति निश्चयः यदि युष्माकं भविष्यति, संस्कृतम् अध्येयं। संस्कृतं कथम् अध्ययनं कर्तव्यम् इत्युक्ते, तत्र द्वे साधने, एकं साधनं संस्कृतपरिसरे उषित्वा शृण्वन् सम्भाषणं कुर्वन् संस्कृतं शिक्षेत, न तु लेखनेन पठनेन। लेखनेन पठनेन किं भवति? ज्ञानं भविष्यति,
वक्तुं सामर्थ्यं न भवति। अतएव विद्या द्विविधा, एका कौशली विद्या, अन्या विवेक विद्या। विवेक विद्यया ज्ञानं भविष्यति, कौशली विद्या किल या अभ्यासेन अनुगता भवति सा भाषा कौशली। यथा नद्यां जलतरणं कुर्वन्ति, जलतरणं तीरे स्थित्वा एवं एवं कर्तव्यमिति ज्ञाने यदि पतति चेत् निमज्जति। तत्तरणं तरण अभ्यासेनैव द्विचक्रिकायानं, द्विचक्रिकायानमिति जानन्ति भवन्तः, अथवा कार्यानं, कार्यानचालनस्य बुद्धिर्नापेक्षिता कौशलम् अपेक्षितं। कौशलं कथं भविष्यति? अभ्यासेनैव भविष्यति। इदानीं भाषाशिक्षणमस्ति किल, एषा कौशलविद्या वा विवेकविद्या वा इति पृष्टे कौशलविद्या। सर्वेषां यः परिसरः तेन सा भाषा अधिगता भवति। अतः ओ अयं जनः संस्कृतेन वदति अतः उत्तमः, संस्कृतेन सम्भाषणे उत्तमो न भविष्यति। संस्कृतमपि एका भाषा वस्तुतः, अस्माकं राष्ट्रस्य शङ्करभाष्यस्य अध्ययने संस्कृतभाषा अध्ययनम् आवश्यकम्। अतः भवन्तः एवं कुर्वन्तु, मत्तूर्ग्रामे वसन्तु मासद्वयं, सर्वदा इति न मासद्वयं, वयं व्यवस्थां कल्पयिष्यामः। संस्कृतसम्भाषणं निरन्तरं शिक्षतु, अथवा अत्र आचार्याः भावस्सन्ति, एकस्य पादं गृहीत्वा मम शाङ्करं भाष्यं संस्कृतमाध्यमेन अध्यापनीयं, मदय एतन्न अन्यया भाषया न, संस्कृतमाध्यमेनैव प्रत्यहम् अहं शृणोमि। के कति जन दिनानि क्लिष्टानि भवेयुः, मम मनसि आश्चर्यमिदम्, अस्माकं देशे आङ्ग्लभाषा नासीत्, ते कान्वेण्ट् मध्ये आगत्य कं खं खं, किं किं कं कं नाम सुखं, कं खं खम् इति वदन्ति। अरे एतेन किं भवति? ते जानन्ति, तेषां तन्त्रं समीचीनं, भाषाज्ञाने पुस्तकपठनं नावश्यकं, लेखनी नावश्यकी, एकम् आवश्यकं श्रवणं सम्भाषणं। श्रवणसम्भाषणकाले या शिक्षयति माता वा आचार्यो वा, तस्य परमं प्रेम अत्यन्तं सहना आवश्यकी। शिशोः धैर्यं, दोषं कुर्यात्, चलतः कदाचित् स्खलनं भवति। अहमपि यदि अत्र आगत्य अस्य प्रादेशिकभाषायाः शिक्षणं करिष्यामि, अत्र उपविश्य शिक्षणीयं, किन्तु मम इदानीं अहं वृद्धः न शक्यते इति अहं चिन्तयामि, भयमस्ति। भयं नाम भयं न, यद् यदस्ति किल मलयाळं, मलयाळम् अद् तद् कथं वदन्ति? अस्माकं ग्रामे पूर्वम् आसीत् किञ्च केचन मलयाळजनाः, इदानीं न सन्ति। कष्टम्, एका भाषा शिक्षणीया तर्हि उपायद्वयम्, एकं परिसरे वसेत्, द्वितीयं संस्कृतमाध्यमेनैव शृणुयात्, अन्यथा न कथञ्चित् भविष्यति, इदं निश्चितं। तर्हि भाषाज्ञानं सिद्धमिति चिन्तयामि। ततः परं वृत्तिः कल्पनीया, वृत्त्यर्थं स्वतन्त्रा वृत्तिः आवश्यकी इति मम मतं। प्रायेण वृत्तिः परतन्त्रा नैव भवेत्, परतन्त्रा नाम अन्याधीना इति। जीवने अस्माकं इदं परमं लक्ष्यं सर्वदा अहं स्वतन्त्रः स्यां, मम ज्ञानम् आवश्यकं, किमर्थं? स्वातन्त्र्यार्थं। धनम् आवश्यकं, किं प्रयोजनं? स्वातन्त्र्यार्थं। व्यवहारः आवश्यकी, व्यवहारः आवश्यकः, किं प्रयोजनं? स्वातन्त्र्यार्थं, सर्वं स्वतन्त्रः स्यामिति। तर्हि स्वतन्त्रार्थं परतन्त्रः भवति, तत्र गत्वा धनं प्राप्तुं तर्हि कथं भवति? अतः अहं वदामि, स्वतन्त्रावृत्तिः उत्तमोत्तमा, किन्तु इदानीं न लभ्यते, अत्र नैव शक्यते इति वदन्ति, तर्हि भवतां यथेच्छया कर्तुं शक्यते। किन्तु ग्रामं त्यक्त्वा नगरं गच्छति, नगरं त्यक्त्वा पारदेशिको परदेशं गमिष्यति, एतत्तु सर्वथा दुष्टं, नाङ्गीकरिष्यामि। अतः कर्म कुर्वतः अन्नं सम्पत्स्यते, यद्यपि अतीव ऐश्वर्यं न भवति, यः कश्चित् अलसः न भवेत्, सर्वदा कर्म कुर्यात् तर्हि तस्य अन्नम् उत्पद्यते। अन्नं न भवति इति न, वस्तुतः अन्नं
अत्र लिखितं ललाट लिखितं अन्नमिति वदन्ति यथा कथञ्चिदस्तु कार्यं कुर्यात् एवं वृत्त्यर्थं कार्यं कुर्वीत तदावश्यकं ततः परं कालः कियान् प्रतिदिनम् अस्माकं प्रातरारभ्य यावत् सुप्तिपर्यन्तम् अष्टादशघण्टाः लभेरन् षड्घण्टाः निद्रार्थं गताः अष्टादशघण्टाः इत्युक्ते तेषु शरीरयात्रार्थं घण्टात्रयं वा घण्टाचतुष्टयं वा गमिष्यति स्नानादिकं शौचादिकम् इतरः का इतरेषु कालेषु वृत्त्यर्थं षड्घण्टा तर्हि इतरे कालाः किं कथं नयन्ति केवलं टी वी दर्शनं अय्यो राम तत्र सर्व प्रपञ्च एव कल्पितः इति वेदान्ते वदन्ति तत्र एका पेटिका आलस्यपेटिका उपविश्य पठन्ति पश्यन्ति निरन्तरं तत् किं बोधयति व्यर्थः कालः अतः कालः अस्माकं कामधेनुः स व्यर्थो नैव नेयः अवश्यं यथा कथञ्चित् गीताः पठनीयाः गीतासु उक्ताः न शक्यते अर्थोऽपि ज्ञेयः बहु कष्टं नास्ति अहं वदामि गीता प्रत्यहं यः कश्चित् पारायणं करिष्यति सरला भाषा कश्चन अर्थबोधो भविष्यत्येव नूनं सर्वथा शाङ्करं भाष्यमपि सरलं संस्कृतम् अतः एकं गृहीत्वा प्रत्यहम् एकघण्टा वा घण्टाद्वयं वा शाङ्करं भाष्यं गुरुमुखेण श्रोतव्यं स्वयमध्येतव्यमिति न वदिष्यामि यतः तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् स्वयं नैव शास्त्रज्ञोऽपि स्वयम् आत्मान्वेषणं न कुर्यात् एतावता उक्तं नीतिशास्त्रं नाम कदापि कामक्रोधादिकं न भवेत् तदर्थं गीतासु अस्ति किं किं भविष्यति इति इदानीं किञ्चित् प्रस्तूय अग्रे गमिष्यामि कथं भवति इति स्थितप्रज्ञस्य आचार्यस्य अन्वेषणम् अत्र बहवः सन्ति कः स्थितप्रज्ञ परीक्षा न करणीया वस्तुतः प्रेम्णा अस्माकम् उचितः गुरुः कः इति गुरोरन्वेषणं स्थितप्रज्ञस्य अन्वेषणं स्वयं साधकोऽपि जिज्ञासुरपि स्थितप्रज्ञत्वे कल्पनीयः कथं प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तथो तदोच्यते तदा उच्यते प्रजहाति प्रकर्षेण जहाति किं प्रजहाति परित्यजति कामान् गीतासु सर्वथा काम एव परमशत्रुः मनुष्यस्य परमशत्रुः कः काम एव ज्ञानिनो नित्यवैरिणा भगवान् कथयति काम एष क्रोध एषः इत्यादिकम् उक्त्वा विहाय कामान् यः सर्वान् आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकान् अतः कामत्यागः करणीयः इति विशेषः स्थितप्रज्ञस्य स्थितप्रज्ञे द्विधा एकः साधकः शिष्यः अन्यः ज्ञाननिष्ठः ब्रह्मज्ञानी ब्रह्मज्ञानिनः कामत्यागः स्वतःसिद्धः यतः आत्मारामः आत्मक्रीडः आत्ममिथुनः तस्य कामो न भवति साधकस्य किं भविष्यति लोके सर्वे गच्छन्ति एष एक एव गुरुम् अनुसरति मनसि खेदः भवति मम नास्ति अहं किं करिष्यामि सर्वे सिनेमा गच्छन्ति अन्यत्र अन्यत्र गच्छन्ति इति तथा कदापि न भवेत् सर्वदा कुतूहलं परित्यजेत् आसक्तिं बाह्यविषयेषु सर्वथा परित्यजेत् कुतः कामः त्यक्तव्यः इत्युक्ते कामप्रेम्णोः परस्परं विरोधः इदमेकं निश्चेतव्यं कामः बहिः क्षिपति प्रेम अन्तः निरीक्षते त्यागेन प्रेम लभ्यते कामस्तु बहिः लोभेन प्रवर्तते कामस्य परिवारः महान् षोडशे अध्याये वदति दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च बहु विस्तरेण उक्ति अतः कामः तेषां मूलः अनर्थहेतुः वस्तुतः अविद्या अनर्थहेतुः इति वक्तव्या आसीत्
तथापि नोक्तम मुमुक्षूणां कामत्यागे प्रयत्नः कर्तव्यः अविद्याहरणं तु गुरोः अस्माकं दायित्वं नास्ति शास्त्रमस्ति गुरुरस्ति ते कुर्वन्ति अविद्यां कथमपि बाधन्ते वयं तु कामत्यागं कृत्वा गुरुशरणं गृह्णीमः गुरुचरणं मम शरणं अन्यत् किमपि नावश्यकम् एवं यदा कामान् प्रजहातीति प्रजहातीति कुतः इत्युक्ते निद्राकाले कामो न भवति टेम्पररि तत् तात्कालिक अतः प्रकर्षेण जहाति अथवा अग्रे कथयति यदा ज्वरादिपीडा भविष्यति तदापि कामः न भवति भोजनापेक्षा एव न भवति कुतः कामः इदानीं बहु कष्टं सर्वत्रापि दोषः वर्तते अतः रोगादिकम् उत्पन्नं प्रायेण कामः अपगच्छति तत् पूर्णं न तात्कालिकं रोगापागते पुनः आगमिष्यति अत एव अग्रे कथयति प्रजहाति इति पदेन सर्वानपि कामान् प्रजहाति परित्यजति सर्वानपि आत्मरूपेण पश्यति यदा अहमस्मि इति पश्यति अहम् अहं स्यां न भवति कामः आत्मने कामो नोत्पद्यते अनुभवविरोधात् अतः प्रजहाति ब्रह्मनिष्ठः अथवा साधकः यदा सर्वान् मनोगतान् मनोगतान् इति पदेन सर्वे कामाः मनसि श्रिताः कामायेस्य हृदि श्रिताः यदा सर्वे प्रमुच्यन्ते कामायेस्य हृदि श्रिताः बुद्धौ अस्ति बुद्धौ कथं कामः उत्पद्यते इत्युक्ते प्रथमं कुतूहलं किं किमस्ति पश्यामः इति द्वितीयस्तरे आसक्तिः किञ्चिदिव अस्माकं ग्रामे एकः इति नश्य इति यत्रापि अस्ति वा न वा न जाने पूर्वजैव आसीत् नश्यं किञ्चित् कापि पिबतु पीत्वा पश्यतु किञ्चित् ईषत् एवं कुतूहलेन पिबति द्वितीयदिने अपेक्षा भवति त आसक्तिर्भवति अपेक्षा अपेक्षा भवति चेत् अनन्तरम् अडिट् भवति परित्यक्तुं न शक्यते तथा दुर्व्यसने पतिष्यति कामः सर्वदा कुतूहलेन तत् किं तत् किं तत् किम् इति कः किं कर्मा इत्यव्यापृतबुद्धिः इति षष्ठे अध्याये कथयति अस्माकं कुतूहलं कदापि न स्यात् कुतूहलं कथं नश्यति अन्यत्र व्यापृततया मनः मम अस्माकं भाषायां वयं वदामः मम समयः नास्ति टी वीं द्रष्टुं तादृशं समयं निक्षिपेत् मम काले एव नास्ति किं करिष्यामि सिनेमा द्रष्टुं समयः नास्ति जल्पनं कर्तुं समयः नास्ति दद्यान्नावसरं किञ्चित् कामादीनां मनागपि आसुप्तेरामृतेः कालं नयेत् वेदान्तचिन्तय एवं मनोगतान् सर्वानपि कामान् यदा परित्यजति तदा भाष्यकारः प्रश्नं उत्थापयति यदि कामान् त्यजति सुखमेव नास्ति मनुष्यः कामी एव कामरहितः किम् अचेतनो वा मनुष्यः मनुष्यः सर्वदा कामयुक्तः अतः कामेन विना सुखं नास्ति इति लौकिकानां भ्रान्तिः सुखस्य साधनं कामः न सुखस्य साधनं किं परमं प्रेम स्मरतु भवतां अत्र प्रेम्णि एकं वाक्यमस्ति स्पर्शयोगो वै नाम सर्वसत्त्वसुखोहिता इति किमपि न स्पृशति परमं प्रेम ब्रह्मज्ञानिनः कमपि वस्तु न स्पृशति पुरुषमपि न स्पृशति स्त्रियमपि न स्पृशति स्पर्शयोगः किमपि स्पर्शम् अकृत्वा तादृश आनन्दे वर्तते परमप्रेम्णि तद् ज्ञानं कीदृशं स्यात् भगवानपि तथैव सर्वेषु हृदयेषु वर्तते अस्मासु अत्यन्तं स्निह्यति विशेषतः भक्त्यानां यो मद्भक्तः स मे प्रियः भक्तिमान् मे प्रियो नरः इत्यादि भक्तेषु विशेषतः भक्तिः मम एकः प्रश्नः आसीत् जीवने प्रेमसम्बद्धः भवति किल प्रेम्णा अभिमानः पतिपत्न्योः प्रेम पितापुत्रयोः प्रेम मातापुत्रयोः प्रेम एवं भवति किन्तु परिशुद्धं प्रेम कुत्र अस्ति इति अन्वेषणम् अहं बहुधा चिन्तितवान् अन्ते ज्ञातं मम जीवने बाल्यादारभ्य एतावता कालेन सर्वं प्रेम अनुभूतवान् नानाविधं प्रेम वयस्यानां प्रेम पितॄणां प्रेम अन्यपत्नी सर्वम् अनुभूतवान् अन्ततो एकः निश्चयः जातः
गुरु प्रेम एव परमं प्रेम परिशुद्धं प्रेम निर्व्याज रमणीयं प्रेम गुरु प्रेम अन्यत् सर्वं स्वार्थं केवलं स्वप्रयोजनं अतः लौकिकं प्रेम यदस्ति तत्र मिथ्याभिमानेनोक्तम् अतएव भगवता भाष्यकारेणोक्तं भ्रान्तिप्रत्ययनिमित्त स्नेहविच्छेदादिनिमित्तौ आत्मनः शोकमोहौ दर्शितौ कथं भगवतः भाष्यकारस्य वचनानि यदि एकम् एकं वाक्यं शृणुमः धन्यं मन्यन्ते आत्मानं तादृशं वाक्यम् एवम् आत्मन्येवात्मना तुष्टः इति आत्मन्येवात्मनाम आत्मप्रेम आत्मीयप्रेम इति प्रेम द्विविधम् आत्मप्रेम अनुभवरूपम् आत्मीयप्रेम कल्पनारूपम् तत्रापि कल्पनारूपेपि द्विधा आत्मीयप्रेम्णि सत्सङ्गे सद्गुरौ आत्मीयप्रेम चेत् किञ्चित् उत्तमं वस्तुतः आत्मप्रेम परमात्मन्येकस्मिन्नेव नान्यत्र परब्रह्मणि तद् अनुभवरूपं प्रेम अत एव यदा अनुभवरूपं परमं प्रेम सा पराभक्तिः ज्ञाननिष्ठा इत्युच्यते इति अष्टादशे अध्याये भगवान् भाष्यकारः कथयति पराभक्तिः ज्ञाननिष्ठा आत्मरूपं प्रेम अहमस्मि इदं सर्वम् इति अहमस्मि इति केवलं वाक्यं न स्वानुभववाच वचनं परमं प्रेम तत् तादृशं प्रेम यदि जीवने स्यात् स कुत्र कुतो वा सानन्दः न स्यात् परमानन्दरसे सन्तृप्तः अहं यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तादृशं परमं प्रेम लब्ध्वा आत्मप्रेम्णा आत्मन्येव सन्तुष्टः सः स्थितप्रज्ञः इदानीं स्थितप्रज्ञः गुरुरपि स्यात् शिष्योऽपि स्यात् गुरुशिष्योयोः अनन्यतासम्बन्धः अनन्यप्रोक्ते गतिरत्र नास्ति एवं गुरौ शिष्यस्य तादृशं प्रेम स्यात् मम प्रश्नः आसीत् कृष्णस्य अर्जुने प्रेम अर्जुनस्य कृष्णे प्रेम तयोः उत्तमं प्रेम किं कस्य इति कृष्णस्यैव वा अङ्गीकरिष्यामः कुतः आचार्यः सः वस्तुतः कृष्णार्जुनयोः सख्यमासीत् महाभारतकथा सर्वैः श्रुता तथापि शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् इदं वाक्यं यावता नोच्यते तावता अध्यात्मं नैव बोधयति सहैव भोजनं सहैव शयनं सहैव क्रीडा सः एकात्मता कृष्णार्जुनयोः कदापि भिन्नात्मता नास्ति अहमेव अर्जुनः अर्जुन एव कृष्णः तथापि कदा उक्तं कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् एवं यदा शिष्यत्वम् उपगतः अर्जुनः तदैव भगवता आचार्यत्वेन उक्तम् अशोच्यान् इत्यादि एवम् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः इति ज्ञाननिष्ठो वा शिष्यो वा उभयोरपि भवेत् यतः तस्य साधकत्वात् अनन्तरं मनुष्यस्य प्रारब्धवशात् दुःखानि भवन्ति सुखमपि आगच्छति अस्माकं प्रयत्नेन सुखं दुःखं न भवति पूर्वप्रारब्धवशात् पुण्यम् अस्ति चेत् अनिच्छन्नपि सुखं भवति पापमस्ति अनिच्छन्नपि दुःखं भवति तदा कथं स्यादिति दुःखेषु अनुद्विग्नमनाः उद्विग्नं मनः न भवेत् यदि उद्वेगः भवति चेत् जीवने भयम् उद्वेगः सन्देहः एतत्त्रयं परमशत्रवः सन्देहः अस्ति चेत् किमपि कर्तुं न शक्यते सन्देहः येषां मनसि वर्तते तैस्सह गन्तुमेव कष्टं तैस्सह वस्तुमेव कष्टं भूकष्टकरं सन्देहः संशयः पापिष्ठतमः नायं लोकोऽस्ति न परः न सुखं संशयात्मनः पतिपत्न्योः संशयः भवति चेत् गतः दाम्पत्यसम्बन्धः एव नष्टः गुरुशिष्ययोः संशयः न भवेत् एवं संशयः भयम् उद्वेगः एतत्त्रयं सर्वथा परित्यजेत् अतः दुःखेषु अनुद्विग्नमनाः दुःखं भवति कश्चन म्रियते कश्चिज्जायते कथयति जातस्य हि ध्रुवो मृत्युः
किमपि कर्तुं न शक्यते। अर्जुनस्यैव अभिमन्युः कृष्णार्जुनयो युद्धे एव मृतः किं कर्तुं शक्येत। एवं दुःखेषु स्वयं प्राप्तेषु अनु भाष्यकारः प्राप्तेषु इति अत्र भाष्य विवृणोति। प्राप्तेषु नाम प्रारब्धवशात् प्राप्तेषु न उद्वेगं प्रक्षुभितं दुःखप्राप्तो कुर्यात्। सुखेषु सुखम् एकं प्रारब्धवशात् भवति, पुनः पुनः तत् मनसः चाञ्चल्यम् उत्पादयति। बहु सम्यक् आसीत्, पुनः अद्वैताश्रमं गमिष्यामि इति भवति मनसि मनः। व्यवस्था कीदृशी, बहु सम्यक्। अत्र ग्रामनाम विस्मृतवान् अहं, विस्मरणशीलः। कोल्लूरु वा कोल्लूर्, अद्वैताश्रममिति स्मरामि, अन्यन्न जानामि। बहु विस्मरणशीलः सर्वदा अहं, कस्यापि नाम क्षम्यतां, कस्यापि नाम न स्मरामि। वदामि तत्र, ओ भवान् परिचितः परिचितः इति, ग्रामं गत्वा सर्वं विस्मरामि। किमपि वयसा दोषेण वा अथवा मनसि इच्छा नास्ति वा, एतेषां बहु कालात् परिचयात् भाष्यमधीते इति तस्य स्मरामि अहं। सर्वस्य स्मरणं न भवति, अस्तु नाम विस्मरणमेव वरम्। एवं वीतरागभयक्रोधः, अत्र वीतरागभयक्रोधः इति वचनमस्ति किल, विशेषः अस्ति। भाष्यकारः वदति रागभयक्रोधः स्वयं दूरम् अपगताः, एषः त्यक्तवान् इति, त्यक्तवान् इति न। आचार्यं रागः क्रोधः भयम् एतं स्वयं दूरं गताः। वीताः येभ्यः, येभ्यः दूरं गताः वीतरागभये, यस्मात् स्थितधीः, यस्मात् सः वीताः विगताः, यस्मादिति वदति, येन इति वक्तव्यमासीत्। तृतीया नोक्ता, तृतीया बहुव्रीहिः न, पञ्चमी बहुव्रीहिः, विशेषः भाष्यकारस्य। अतैव अहं चिन्तयामि, भाष्ये अधीते व्याकरणं, मीमांसा, न्यायः, धर्मशास्त्रं सर्वमत्र विद्यते, नीतिशास्त्रं, लौकिको व्यवहारः, सर्वमपि। आत्मसन्तृप्तिः, परमा शान्तिः, परमः आनन्दः, किं तेन न सिध्यति, शङ्करचरणं मम शरणम्, अन्यत् किमपि नास्ति। एवं स्थितधीर्मुनिरुच्यते। अनन्तरं यः सर्वत्रानभिस्नेहः तत्तत् प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा। सर्वत्र गच्छामः, अयो भवता आगमनेन महान् आनन्दः जातः इति, तत् व्यवहार उपचाराय, कुत्रापि स्नेहः न भवति। एतत् नाटकमिति नैव चिन्त्यतां, तस्मिन् काले मम इच्छा भविष्यति, तथापि सर्वत्र अनभिस्नेहः, असङ्गो ह्ययं पुरुषः। मम आश्चर्यं, साक्षी हृदये वर्तते, एषा अवस्था जाग्रदवस्था प्रपञ्च महान्, एताम् अवस्थां सर्वथा अपहाय स्वयम् एकाकी गई ईषदपि साक्षिणः दुःखं नास्ति। तादृशः स्वप्नः आसीत्, यो इतोपि सिंहासने नोपविष्टः, तावता स्वप्नः अपगतः, तथापि साक्षिणो दुःखं नासीत्। एवं भवितव्यम्, एवमासीदत्र व्यवस्था, उत्तमः प्रकोष्ठः, काले काले यद्यदपेक्षते, भारद्वाजातिथ्यं, भारद्वाजाश्रमातिथ्यं, तादृशमातिथ्यमत्र, तथापि सर्वत्र अनभिस्नेहः, श्वः परश्वः गमिष्यामि, अयमेव धर्मः। एवं नाभिनन्दति न द्वेष्टि शुभाशुभं, शुभं वा अशुभं वा प्राप्य नाभिनन्दति न द्वेष्टि। वस्तुतः मम इदं जीवने कमपि नैव नीचबुद्ध्या पश्येत्, नाभिनन्दति, एषः मूढः आगच्छति, अन्यः बुद्धिमान् आगच्छति, एषः लौकिकव्यवहारदृष्ट्या कुशीलः, कुजातिः, अन्यः उत्तमः, सर्वानपि तथैव। सर्वत्र भगवानेव किल तत्रूपेण वर्तते, अतः सर्वेष्वपि भगवद्भावना, भगवती बुद्धिरस्ति किल, सर्वव्यवहाराय उत्तम। अहं मतवान् जीवने, मम भ्रातृपुत्र एकः मन्दबुद्धिरासीत्, मन्दबुद्धिर्नाम बुद्धिः लोके, लोकदृष्ट्या तस्य बुद्धिरेव नास्ति, किन्तु सः सर्वथा लोकोपकारी, निरन्तरं राममन्दिरं गमिष्यति, निरन्तरं भजनं करिष्यति, किन्तु वार्ता सम्यक् नासीत्। अनन्तरं तस्यां कथां कथयिष्यामि, कालः कः, कुशो समयः गतः, क्षम्यतां। सः माम् आगत्य माम् आलिङ्गनं करोति स्म, जनाः पश्यन्ति, अस्य तस्य कः सम्बन्धः इति, सम्बन्धः नापेक्षितः, स मां प्रेम्णा आलिङ्गति, यः प्रेम्णा आलिङ्गति तस्य अहं वशः, भगवानेव वशीभवति, अहं कः,
अतः तस्य अन्ते मम एकं दुःखं स जीवने मध्ये वयसि मृतः न केवलं मृतः तस्य संस्कारम् अहमेव कृतवान् अन्यः कोऽपि नासीत् यदा तस्य शरीरे अत्र हृदये अग्निः निधातव्या मैनमग्ने विदहो मा भिशोचो मा स्यत्वचं चिक्षिपो मा शरीरं यदा श्रुतं करवो जातवेदो अथे मेनं प्रहृणतात् पितृभ्यः इति वदन् अग्निं स्थापयन् रोदनं कृतवान् भवता आलिङ्गनं कृतवान् अहम् अग्निं स्थापयामि भवतः वक्षसि किं करिष्यामि एष नियमः काले इति एवमभूत् अत एव अहं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता श्लोकद्वयमस्ति शीघ्रं समापयामि यदा संहरते चायं कुर्मोऽङ्गानेव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यथा कूर्मः जले सञ्चरति उपरिष्टात् एकपाषाणखण्डः पतति पञ्च तस्य चत्वारः पादाः पादा वा हस्तो वा एकं मुखं सर्वमपि उपसंहरति एवम् अस्माकमपि पञ्च इन्द्रियाणि तत्र विशेषतः ज्ञानेन्द्रियाणाम् उपसंहारः कर्तव्यः अत एव तृतीये अध्याये भगवान् कथयति यस्तु इन्द्रियाणि मनसा नियम्यारभतेऽर्जुन इन्द्रियाणि ज्ञानेन्द्रियाणि मनसा नियम्य कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते बहु सम्यक् उक्तम् अर्थः निरन्तरं यः कार्यः करोति स एव शुद्धः स एव साधुः प्रातरारभ्य चतुर्वादने उत्थाय रात्रौ सुप्तिपर्यन्तं स्वयं यः निरन्तरं कर्म करोति स एव साधुः अत एव भोगात् इन्द्रिय ज्ञानेन्द्रियाणि उपसंहृत्य सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा मम गुरवः आसन् किल पञ्चाशीतितमे वयसि पञ्चाशीतिर्नाम 85 ततः परम् अहम् आसं तेषां प्रातरारभ्य आसुप्तिपर्यन्तम् एकं क्षणमपि तूष्णीमासनम् आलस्यमिति नास्ति निरन्तरं कर्म लेखनं पाठनं संवाद चिन्तनं तदेव पः तस्य न केवलं तस्य तस्य सन्निधौ ये वसन्ति तेषामपि कार्यं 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 वा उयुपौ दूरं गच्छन्ति स्म तथा यदि ब्रह्मज्ञानिनां सन्निधौ वसन्ति निरन्तरेण कार्यं कर्तव्यम् एकं क्षणमपि तूष्णीम् आयासः जातः उपवेष्टुं न मुञ्चन्ति तत् अवश्यं तथा एवम् इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता अन्तिमश्लोकः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते इदम् उत्तमं प्रायेण लोके वैराग्यं नाम खेदमनस्काः इति वदन्ति न उत्तमप्रेमिणः इति वदामि परमप्रेमिणः परमार्थप्रेमिणः विषया विनिवर्तन्ते निराहारस्य शिवरात्र्यां वा एकादश्यां वा ये उपवासं करिष्यन्ति तेषाम् अद्य किमपि मास्तु इति वदन्ति अन्तः अस्ति रागः अत एव विषयः निराहारस्य नैवापगच्छन्ति रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते परं रसं परमात्मानं यः प्रेम्णा स्वानुभवेन पश्यति सः सन्तृप्तः तेषां शान्तिः शाश्वती नेतरेषां तेषां सुखं शाश्वतं नेतरेषां नित्यो नित्यानां चेतनश्चेतनानां एको बहूनां यो विदधाति कामान् तमात्मस्थं ये अनुपश्यन्ति शास्त्राचार्योपदेशम् अनु स्वानुभवेन अनु ये पश्यन्ति तेषां सुखं शाश्वतं नेतरेषाम् ॐ नारायण नारायण नारायण